नमो नमः। विगतकक्षायाम् अस्माभिः प्रतिविषयाध्यवसायो दृष्टम् इति एषा कारिका पठिता आसीत्। अस्यां कारिकायाम् अस्माभिः प्रतिविषयाध्यवसायो दृष्टम् इति अंशः ज्ञातः। पुनश्च अनुमानसामान्यस्य लक्षणम् अपि अस्माभिः ज्ञातम्। ततः परं त्रिविधम् अनुमानम् आख्यातम् इति कारिकांशः इदानीं विचार्यते। तर्हि अनुमानं त्रिविधम् अस्ति इति कारिकाकारेण उक्तं। सांख्यतत्त्वकौमुदीकारेण अनुमानस्य आदौ भेदद्वयं प्रदर्शितं, वीतम् अवीतं च। वीतं नाम किम्? अन्वयमुखेन प्रवर्तमानं विधायकं वीतम्। अवीतं किं? व्यतिरेकमुखेन प्रवर्तमानं निषेधकम् अवीतम्। अतएव शेषवत् परिशिष्यते इति शेषः। अतः परिशेषानुमानम् इत्यपि संज्ञा अस्ति अवीतस्य, शेषवत् अनुमानस्य। वीतस्य भेदद्वयं पूर्ववत् सामान्यतो दृष्टं च। एतत् पूर्ववत् सामान्य वस्तुतः एतत् भेदत्रयम् एव स्वीकृत्य, एकं तु पूर्ववत्, द्वितीयं सामान्यतो दृष्टं, तृतीयं शेषवत्। एतत् भेदत्रयम् एव कारिकाकारेण उक्तमस्ति, त्रिविधम् अनुमानम् आख्यातम् इति वचनेन। तर्हि एतेषां त्रयाणामपि स्वरूपं किञ्चित् सारांशरूपेण अस्माभिः ज्ञातव्यम्। एतद् वीतम् अवीतं पूर्ववत् सामान्यतो दृष्टं शेषवत् इति अनुमानस्य भेदत्रयम्। तत्र अन्वयमुखेन प्रवर्तमानं विधायकं वीतं, निषेधमुखेन प्रवर्तमानं निषेधकम् अवीतम् इति सांख्यतत्त्वकौमुदीकारस्य लक्षणम्। तत्र पूर्ववत् अनुमानस्य किं स्वरूपम् उक्तमस्ति? अनुमानस्य भेदत्रयम् उक्तं खलु, पूर्ववत्, शेषवत्, सामान्यतो दृष्टं। शेषवदेव अवीतम् अस्ति, पूर्ववत् सामान्यतो दृष्टम् इति द्वयं वीतम् अस्ति। पर्वतो वह्निमान् धूमाद् इति प्रसिद्धम् उदाहरणम् अस्ति। पश्यन्तु, पर्वतः दृश्यते, तत्र धूमः दृश्यते। अत्र धूमस्य दर्शनेन व्याप्तिबलेन पक्षे पर्वते अग्नेः यद् अनुमानम् अस्ति तत् अनुमानं पूर्ववत् अनुमानम् अस्ति। किमर्थम् इति सांख्यतत्त्वकौमुदीकारेण वाचस्पतिमिश्रेण उक्तं यत् दृष्ट स्वलक्षण सामान्य विषयं तत् पूर्ववत्। यस्य स्वलक्षण सामान्य यस्य स्वलक्षण सामान्यं, यस्य सामान्यस्य स्वलक्षणं दृष्टमस्ति। इदानीं किम् अस्ति? पर्वते अग्निसामान्य विशेषः ज्ञायते, अनुमीयते। एतदा व्यासभाष्ये, योगसूत्रस्य व्यासभाष्ये एतद् उक्तमस्ति। यदा प्रत्यक्षलक्षणे तत्र अस्माभिः पठितं विशेषावधारणप्रधाना वृत्तिः, तथैव अनुमानलक्षणे तत्र उक्तं सामान्यस्य अवधारणं या वृत्तिः करोति सा वृत्तिः अनुमानं। चित्तवृत्तिः एव प्रमाणम् इति सांख्यदर्शने स्पष्टमस्ति इति पूर्वम् अस्माभिः पठितं। तर्हि अत्र पूर्ववदनुमाने विशेषः कः इति जिज्ञासायाम् इदानीं पश्यन्तु, पर्वते वह्नित्वसामान्यविशेषः अनुमीयते। एतस्य वह्नित्वसामान्यस्य स्वलक्षणमस्ति वह्नि। तदस्माभिः पाकशालायां दृष्टः, सः वह्निः दृष्टः अस्ति, सः अग्निः
पाकशालायां दृष्टः अस्ति इत्युक्ते अग्नित्वसामान्यं यदस्ति तस्य अग्नित्वसामान्यस्य स्वलक्षणम् अग्निः। स च अग्निः अस्माभिः पूर्वं दृष्टः अस्ति, अतः दृष्टस्वलक्षणसामान्यविषयम् एतद् अनुमानमस्ति। अत एव एतस्य अनुमानस्य पूर्ववत् इति संज्ञा। स्पष्टं खलु? पर्वतो वह्निमान् धूमात् इति एतत् प्रसिद्धम् उदाहरणं पूर्ववद् अनुमानस्य उदाहरणम् अस्ति। किमर्थम्? यतोहि अत्र पर्वते यस्य अग्नेः अनुमानं भवति सः अग्निः पूर्वं पाकशालायाम् अथवा अन्यत्र लोके अस्माभिः दृष्टमस्ति। यतोहि पर्वते वह्नित्वसामान्यविशेषः अनुमीयते। तस्य वह्नित्वसामान्यस्य स्वलक्षणं वह्निः, स च पूर्वम् अस्माभिः दृष्टः, अत एव दृष्टस्वलक्षणसामान्यविषयम् एतद् अनुमानम् अस्ति। तस्मात् एतस्य पूर्ववत् अनुमानम् इति संज्ञा भवति। अस्तु, इदानीं ततः परम् एतत् पूर्ववत् किं? यद् दृष्टस्वलक्षणसामान्यविषयं तत् पूर्ववत् यथा पर्वतो वह्निमान् धूमात्। सामान्यतो दृष्टं किम्? यत् अदृष्टस्वलक्षणसामान्यविषयं तत् सामान्यतो दृष्टम्। अदृष्टस्वलक्षणसामान्यविषयं नाम यथा अत्र उदाहरणं दत्तमस्ति, यथा रूपादि ज्ञानानि करणवन्ति। एतेन इन्द्रियस्य, यतोहि एतद् रूपादि ज्ञानम् इति क्रिया अस्ति, तर्हि क्रियायाः किञ्चन करणम् अवश्यं स्यात्। तत् करणं किं? यथा छेदनस्य करणत्वेन परशुः ज्ञायते, किन्तु परशुः तु दृष्टस्वलक्षणसामान्यम् अस्ति। किन्तु यदा रूपादिज्ञानं भवति तद् रूपादिज्ञानम् अपि क्रियात्मकम् अस्ति। अतः क्रियायाः किमपि करणं स्यात्। तत् करणं किं? तत् करणमस्ति इन्द्रियम्। तर्हि एतद् इन्द्रियत्वसामान्यस्य स्वलक्षणं भवति इन्द्रियम्। एतद् इन्द्रियं वस्तुतः अतीन्द्रियं भवति, तद् अस्माभिः दृष्टं नास्ति। अतः अदृष्टस्वलक्षणसामान्यविषयम् एतद् भवति। एतत् सामान्यतो दृष्टम् अनुमानम्। एतेन सामान्यतो दृष्टेन अनुमानेन एव अग्रे प्रकृतिपुरुषादीनां सिद्धिः निरूपयिष्यति ग्रन्थकारः। शेषवत् किं? शिष्यते परिशिष्यते इति शेषः। स एव विषयतया यस्य अनुमानज्ञानस्य अस्ति तत् अनुमानं शेषवत्। इदानीं शब्दः आकाशस्य गुणः इति यदा नैयायिकाः साधयन्ति तत् केन अनुमानेन? शेषवत् अनुमानेन। कथम् इत्युक्ते तत्र नवद्रव्याणि सन्ति, नवसु द्रव्येषु आकाशं व्यतिरिच्य यानि अष्टद्रव्याणि सन्ति तेषाम् अष्टानाम् अपि द्रव्याणां गुणः शब्दः भवितुं नार्हति इति पूर्वं साधयन्ति। किन्तु शब्दः गुणः अस्ति इति पूर्वं साधयन्ति। शब्दस्य गुणत्वसिद्धिः अस्ति। पुनः यः कश्चित् गुणः भवतु सः द्रव्याश्रितः एव भवति। गुणः द्रव्याश्रितः एव तिष्ठति। अष्टसु द्रव्येषु यदि शब्दः आश्रितः नास्ति, एतेषाम् पृथिव्यादि अष्टद्रव्याणां यदि गुणः शब्दः नास्ति, तर्हि आकाशः एव शिष्यते, परिशिष्यते। तर्हि परिशेषात् शब्दः आकाशस्य गुणः इति अनुमानं साधयन्ति। एवं पूर्ववत् सामान्यतो दृष्टं शेषवत् इति अनुमानस्य भेदत्रयं कारिकाकारेण सूचितं। तस्य
उत्सोदाहरणं व्याख्यानं तत्त्वकौमुदीकारेण यथा कृतं तथा, यतोहि साङ्ख्यतत्त्वकौमुदी भवतां पाठ्यक्रमे नास्ति इति कारणतः तत्र बहु विस्तरं न क्रियते। केवलं ये मुख्याः अंशाः भवद्भिः कारिकायाः अवगमनाय अपेक्षिताः ते अत्र उक्ताः। ततः परम् इदानीं किम् अभवत्? प्रतिविषयाध्यवसायो दृष्टं। किमस्ति अग्रे? कारिकां वदन्तु, कश्चिदेकः वदतु कारिका। आस्था कारिकां श्रावयतु। प्रतिविषय अध्यवसायो दृष्टं त्रिविधम् अनुमानम् आख्यातं तल्लिङ्गलिङ्गिपूर्वकम् आप्तं श्रुतिराप्तवचनं तु। किं पठनीयं? तल्लिङ्गलिङ्गिपूर्वकम्। इदानीं पश्यन्तु, प्रतिविषयाद्यवसायो दृष्टम् इति भागः अस्माभिः पठितः। पुनः त्रिविधम् अनुमानम् आख्यातं तल्लिङ्गलिङ्गिपूर्वकम्। यत् लिङ्गलिङ्गिपूर्वकं तद् अनुमानं तच्च त्रिविधम् आख्यातं कथितम्। एतावत् अस्माभिः पठितम्। इदानीं कारिकायाः अंशः अवशिष्टः आप्तश्रुतिराप्तवचनं तु। आप्तश्रुतिः आप्तवचनं तु। अत्र लक्ष्यमस्ति आप्तवचनम्। अत्र लक्षणे आप्तवचनं यत् पदमस्ति तत् पदं लक्ष्यभूतं, लक्ष्यं पदम्। कस्य लक्षणं क्रियते? आप्तवचनस्य, नाम शब्दप्रमाणस्य। आप्तवचनस्य इत्युक्ते शब्दप्रमाणस्य लक्षणं क्रियते। किं लक्षणमस्ति शब्दप्रमाणस्य? तर्हि एतद् लक्षणम् आप्तश्रुतिः। आप्तश्रुतिः इति यद् लक्षणं कृतं तस्य तात्पर्यं किम्? आप्ता चासौ श्रुतिश्च इति आप्तश्रुतिः। आप्ता इत्युक्ते किम्? इदानीम् आप्ता चासौ श्रुतिश्च इत्यत्र आप्ता इति श्रुतिः इति, आप्त इति श्रुतिः इति पदद्वयम् आगतं खलु। तर्हि आप्ता इति किम्? प्राप्ता, प्रकर्षेण आप्ता इत्युक्ते युक्ता, समीचीना, तथ्यपूर्णा, अवितथा। इत्युक्ते यत् वस्तु यथा अस्ति तथैव तस्य कथनं यत्र अस्ति। आप्ता इत्युक्ते प्राप्ता, युक्ता इति। श्रुतिः इत्युक्ते किम्? इदानीम् आप्तश्रुतिः इति उक्तं खलु। तर्हि श्रुतिः इति शब्दस्य तात्पर्यमस्ति वाक्यजनितं वाक्यार्थज्ञानम्। पश्यन्तु, अन्यदर्शनानां शब्दप्रमाणस्य यत् स्वरूपमस्ति तदपेक्षया सांख्यदर्शने एतद् वैशिष्ट्यमस्ति। वाक्यजनितं वाक्यार्थज्ञानं कुत्र भवति? श्रोतरि। अतः श्रोतुः या वृत्तिः अस्ति सा वृत्तिः शब्दप्रमाणम् इति उच्यते। अतः शब्दप्रमाणस्य लक्षणम् अभवत् आप्तश्रुतिः आप्तवचनम्। इत्युक्ते आप्तश्रुतिः शब्दप्रमाणम्। तर्हि तु इति किमर्थम् उक्तम्? किमर्थम्? एते चार्वाकादयः अन्येपि चार्वाकादयस्तु अनुमानमेव न स्वीकुर्वन्ति, किन्तु वैशेषिकादयः केचन दार्शनिकाः केवलं प्रत्यक्षम् अनुमानं, यथा बौद्धाः ते प्रत्यक्षम् अनुमानम् एतत् द्वयमेव प्रमाणद्वयमेव स्वीकुर्वन्ति। तर्हि अत्र तु शब्देन अनुमानात् व्यवच्छिनत्ति। अनुमानात् एतद् भिन्नं प्रमाणम् अस्ति। अनुमाने अस्य प्रमाणस्य अन्तर्भावः न भवति इति कथयितुमेव तेन तु इति शब्दः कारिकाकारेण प्रयुक्तः। तर्हि आप्तश्रुतिः इति लक्षणम्, आप्तवचनम् इति लक्ष्यं, तु शब्देन अनुमानात् तस्य भेदः कृतः। आप्तश्रुतिराप्तवचनं तु। इदानीं प्रत्यक्षं प्रमाणं निरूपितम्, अनुमानं प्रमाणं निरूपितं, तस्य भेदत्रयं निरूपितं, पुनः शब्दप्रमाणस्य निरूपणं कृतम्। इदानीं सांख्यदर्शने त्रीणि प्रमाणानि स्वीकृतानि, त्रिविधं प्रमाणमिष्टम् इति अभवत्।
अस्माकम्। इदानीम् अस्माभिः एतद् ज्ञातव्यम्, अन्यदार्शनिकाः एतेभ्यः त्रिभ्यः प्रमाणेभ्यः अन्यत् यानि प्रमाणानि स्वीकुर्वन्ति, यथा उपमानं प्रमाणम् इति नैयायिकाः अपि स्वीकुर्वन्ति, मीमांसकाः अपि स्वीकुर्वन्ति, अन्येपि दार्शनिकाः केचन स्वीकुर्वन्ति। अथवा यथा मीमांसकाः अर्थापत्तिप्रमाणं स्वीकुर्वन्ति, अथवा अभावस्य प्रामाण्यं स्वीकुर्वन्ति, अथवा पौराणिकाः सम्भवस्य प्रामाण्यं स्वीकुर्वन्ति, अथवा केचन ऐतिहासिकाः ऐतिह्यं नामकमपि किमपि प्रमाणमस्ति इत्यपि स्वीकुर्वन्ति। अस्माभिः एतत् सर्वं विवरणं पूर्वं दृष्टमस्ति, कस्य दर्शनस्य जनाः कति प्रमाणानि स्वीकुर्वन्ति इति चर्चा कृता अस्ति पूर्वमपि। इदानीम् अस्माभिः किं ज्ञातव्यं, यदि सांख्यदर्शनं प्रमाणत्रयमेव स्वीकरोति, किं प्रमाणत्रयं? प्रत्यक्षम्, अनुमानं, शब्दः, एतत् प्रमाणत्रयम्। यदि त्रिविधम् एव प्रमाणं सांख्यदर्शनेन इष्टं, तर्हि अन्येषाम् उपमानादीनां प्रमाणानां का गतिः? तेषाम् अन्यदर्शनाभिमतप्रमाणानां सांख्यदर्शनाभिमतेषु प्रमाणेषु कुत्र अन्तर्भावः भवितुम् अर्हति इति प्रश्नः मनसि भवति। तदर्थम् एतत् संक्षेपेण किञ्चित् निरूप्यते। न्यायदर्शनाभिमतस्य उपमानप्रमाणस्य अनुमानप्रमाणे अन्तर्भावः स्वीक्रियते। मीमांसा दर्शनाभिमतस्य उपमानप्रमाणस्य प्रत्यक्षप्रमाणे अन्तर्भावः स्वीक्रियते। अत्र भागद्वयमुक्तम्। न्यायदर्शनाभिमतस्य उपमानप्रमाणस्य अनुमानप्रमाणे अन्तर्भावः। किमर्थम्? न्यायदर्शनाभिमतम् उपमानप्रमाणं किमस्ति इति भवन्तः कदाचित् तर्कभाषायां प्रथमवर्षे, शास्त्री प्रथमवर्षे पठितवन्तः स्युः। स्मरन्तु, यदा कश्चित् नागरिकः वनं प्रति गच्छति, तदानीं कस्माच्चित् आरण्यकपुरुषात् यथा गोस्तथा गवय इति वाक्यं शृणोति। यथा गोः भवति तथा गवयः अपि भवति इति वाक्यं शृणोति। एतद् वाक्यं श्रुत्वा तस्य अर्थं मनसि निधाय सः वनं गच्छति। यदा वनं गच्छति तदा गोसदृशं प्राणिविशेषं पश्यति। तदानीं सः तस्य आरण्यकपुरुषस्य वाक्यं स्मरति, यथा गोस्तथा गवय इति। तत् स्मृत्वा एषः उपमानं करोति। सादृश्यम्, उपमानं नाम सादृश्यं भवति। एतदा सादृश्यबलेन तस्य ज्ञानं भवति, यद् असौ गवय पदवाच्यः, असौ गवय शब्दवाच्यः, असौ प्राणिविशेषः। एषः पुरतः दृश्यमानः यः प्राणिविशेषः अस्ति सः गवय शब्देन उच्यते। तर्हि इत्युक्ते उपमानप्रमाणस्य फलं किं? संज्ञासंज्ञीसम्बन्धज्ञानम्। अत्र सांख्यदार्शनिकाः कथयन्ति यत् आरण्यकपुरुषाद् यद् वाक्यं श्रुतं तज्जनिता या धी बुद्धिः निश्चयः सा तु आगमप्रमाणमेव। यतोहि तत्तु शब्दप्रमाणमस्ति, तेन वाक्यमुक्तं। यदि सः आप्तः अस्ति तर्हि पुनः योऽप्ययं गवयशब्दो गोसदृशस्य प्राणिविशेषस्य वाचकः इति यदस्ति तद् अनुमानप्रमाणमस्ति। यतोहि अनुमानेन एव एतस्य ज्ञानं भवितुम् अर्हति। अतः पृथक्तया एतद् न प्रमाणं स्वीकर्तुं शक्यते। मीमांसादर्शनाभिमते उपमानप्रमाणे कश्चन भेदः अस्ति। कः भेदः? अनेन सः
प्रक्रिया समाना एव, किन्तु सः गत्वा किं पश्यति, वने पुरुषः यदा गौसदृशं प्राणिविशेषं पश्यति तदा सः तस्य उपमितिः भवति अनेन सदृशी मदीया गौः। इदानीं गवयः तु पुरतः एव अस्ति, प्रत्यक्षमेव अस्ति, किन्तु तदा वाक्यार्थज्ञानबलेन यत् सादृश्यं तेन अनुभूतं तत् सादृश्यम् अत्रापि अस्ति तत्रापि अस्ति, सादृश्यम् उभयनिष्ठं खलु। अतः अनेन सदृशी, अनेन गवयेन सदृशी मदीया गौः इति यद् ज्ञानं भवति तद् उपमिति फलमिति, तत्तु प्रत्यक्षमेव अस्ति। यतोहि अत्र यदि सादृश्यं प्रत्यक्षम् अस्ति तर्हि सादृश्यं तु उभयनिष्ठम् अस्ति, अतः उभयत्रापि तत् प्रत्यक्षमेव इति सांख्याचार्याः प्रतिपादयन्ति। अर्थापत्तिप्रमाणं यदस्ति अनुपपद्यमानार्थदर्शनात् तदुपपादकीभूत हेत्वन्तरकल्पनम् अर्थापत्तिः। यथा भवन्तः तर्कभाषायां खण्डनसमये पूर्वभागे पठितवन्तः स्युः, यद् पीनो देवदत्तो दिवा न भुङ्क्ते। देवदत्तः पीनः अस्ति, पीनः इत्युक्ते स्थूलः अस्ति, किन्तु दिवा दिवसे भोजनं न करोति, एतत्तु अनुपपन्नम्, अनुपपत्तिः जाता। यः स्थूलः अस्ति सः तु बहु अधिकं भोजनं कुर्यात्, किन्तु पीनः देवदत्तः दिवसे भोजनं न करोति, अधिक भोजनं न करोति तर्हि दुर्बलः भवेत्, पीनः कथमस्ति। अतः एतस्य देवदत्तस्य यत् पीनत्वं स्थूलत्वम् उच्यमानमस्ति तद् अनुपपन्नम् अस्ति। तदर्थं किं रात्रि भोजनं कल्प्यते। यदा एषः दिवसे न खादति इति सम्यक्, किन्तु रात्रौ बहु अधिकं खादति इति अर्थस्य आपत्तिः प्राप्तिः, तर्हि रात्रि भोजनरूपस्य अर्थस्य प्राप्तिः भवति एतेन अर्थापत्तिप्रमाणेन। अत्र सांख्याचार्याः एतस्य अर्थापत्तिप्रमाणस्य अनुमानप्रमाणे अन्तर्भावं प्रतिपादयन्ति। दिवा अभुञ्जानत्वे सति पीनत्वात् इति हेतुना, इत्यनेन हेतुना तस्य देवदत्तस्य रात्रिभोजनं साधयन्ति। अस्तु, एवं अभाव अनुपलब्धि इति किञ्चन प्रमाणमस्ति, मीमांसकाः स्वीकुर्वन्ति। एतदा मीमांसकेषु भाट्टमीमांसकाः एव स्वीकुर्वन्ति, प्राभाकरास्तु अभावप्रमाणं न स्वीकुर्वन्ति। अस्य प्रमाणस्य प्रत्यक्षेण एव ग्रहणम्, अस्य प्रमेयस्य अभावरूपस्य प्रमेयस्य प्रत्यक्षप्रमाणेनैव ग्रहणम्, अस्य अभावप्रमाणस्य प्रत्यक्षप्रमाणे एव अन्तर्भावः इति मीमांसकाः वदन्ति। नैयायिकाः अपि तथैव वदन्ति। भवन्तः तर्कभाषायां पठितवन्तः स्युः यद् यद् वस्तु येन प्रमाणेन गृह्यते तस्य अभावः अपि प्रत्यक्षेणैव ग्रहीतुं शक्यते। यथा इदानीम् अत्र घटः नास्ति, तर्हि घटस्य अभावः केन प्रमाणेन गृहीतः, तर्हि विशेषणविशेष्यभावसन्निकर्षेण प्रत्यक्षप्रमाणेनैव घटस्य अभावः गृह्यते इति नैयायिकाः अपि वदन्ति। सांख्याचार्याः अपि प्रत्यक्षप्रमाणे एव अभावप्रमाणस्य अन्तर्भावं कुर्वन्ति। अन्यत् संभव इति प्रमाणमस्ति। संभवं नाम किं, यथा कश्चित् वदति अत्र प्रकोष्ठे 10 जनाः सन्ति, तर्हि 10 जनाः सन्ति इत्युक्ते 9 जनाः अपि सन्ति, यतोहि 9 अनन्तरम् एव 10 भवति। 8 अपि सन्ति, 7 जनाः अपि सन्ति, यतोहि 10 संख्यायां 9 अपि सम्भवः अस्ति, 8 जनाः अपि तत्र सम्भवन्ति। 10 संख्यायाम् 8 संख्या भवितुम् अर्हति। एतत् सम्भवप्रमाणम्, एतत् स्पष्टम् अनुमानम् एव अस्ति। अतः तत्र कस्यचित् विचारस्य विशेषरूपेण आवश्यकता नास्ति।
इह वृक्षे प्रेतः निवसति इति वयं ग्रामेषु वार्तां शृणुमः। एतद् ऐतिह्यं प्रमाणम्। ऐतिह्यं यदि प्रमाणं, वस्तुतः प्रमाणं न भवति। किमर्थं? तस्य सांशयिकत्वम् अस्ति। एतत् सत्यं वा तस्य यथा तथ्यं निर्धारयितुं न शक्यते इति कारणतः तत् प्रमाणमेव नास्ति। किन्तु यदि प्रमाणं तर्हि तस्य आगमप्रमाणे अन्तर्भावः भवति। एवम् इदानीं प्रतिविषयाद्यवसायो दृष्टं त्रिविधम अनुमानमाख्यातं तल्लिंगलिंगिपूर्वकम् आप्तश्रुतिः आप्तवचनन्तु इति एषा कारिका अस्माभिः विस्तरेण संक्षेपेण अपि समासेन अपि केचन अंशाः समासेन ज्ञाताः, केषाञ्चन अंशानां किञ्चित् विस्तरेण अस्माभिः अवगमनं कृतमस्ति। यदि अत्र कस्यापि कश्चन प्रश्नः अस्ति तर्हि प्रष्टुं शक्नुवन्ति। अस्ति वा? कस्यापि जिज्ञासा अस्ति वा? नास्ति। अस्तु तर्हि सर्वेभ्यः धन्यवादाः।